व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटिरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतवृषदैरंशभिप्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रस्य भाष्य व्याख्यानं साम्प्रतं प्रचलति। तत्र भगवान् भाष्यकारः पूर्वम् आस्य इति शब्देन आस्य भवानां ताल्वादिस्थानानां ग्रहण भवति इति व्याख्यातवान्। प्रयत्न शब्देन अत्र तत्र प्रारंभः यत्नः प्रयत्नः एवं रूपेण तस्य सम्यक् व्याख्यानं कृतवान्। एकदेशी तया यद्यपि तुल्यास्य प्रयत्नम् इत्यत्र अनेके समासाः दर्शिताः येषां पूर्वं चर्चा विहिता आसीत्, किन्तु साम्प्रतं तत्र आस्यं च प्रयत्नस्य इति आस्य प्रयत्नौ तुल्यौ आस्य प्रयत्नौ यसतत् तुल्यास्य प्रयत्नम् एतदेव समास व्याख्यानं भगवता भाष्यकारेण स्वीकृतं वर्तते। अधुना तत्र वार्तिककारः कथयति अत्र तस्य इति पदस्य योजना तत्र करणीया सूत्र। प्रश्नः भवति यद्यपि अयं विचारः कथं वार्तिककारेण विहिता इत्यपि तावत् विचारणीयं वर्तते। प्रायः सर्वे विचाराः सिद्धान्ततया भवन्तु न वा भवन्तु चेत् तत्र कथञ्चित् विचारः भवितुमर्हति तर्हि सः विचारः तत्र दीयते। अतएव एतस्मिन् सूत्रे तस्य इति तु वक्तव्यम् एव रूपेण भाष्यकारः तस्य इति कात्यायनवाक्यस्य व्याख्यानं विदधाति। तत्र प्रयोजन विषये प्रश्नः भवति किमर्थं तस्य इत्यस्य योजना तत्र करणीया। भाष्यकारः विदधा तत्र व्याख्याति यो यस्य तुल्यास्य प्रयत्नः स तस्य सवर्णसंज्ञः यथा स्यात् कश्चन अन्यः न भवेत् एतदर्थं तस्य इति वचनं तत्र योजनीयम्। अन्यस्य तुल्यास्य प्रयत्नः अन्यस्य सवर्णसंज्ञो मा भूत् इति। यतोहि चेत् तस्य इति वचनं न स्यात् तर्हि कस्यचित् अन्यस्य वर्णस्य सवर्णस्य अन्यस्य तत्र संज्ञा कथमचित् स्यात् तर्हि तस्य न भवेत्। अतएव तत्र यत् तत् इति योजनीयम्। तस्य यस्य तुल्यास्य प्रयत्नः तस्य सवर्णसंज्ञा एवं रूपेण तस्य इति वचनस्य तत्र आवश्यकता वर्तते। तत्र विचारः भवति चेत् तस्य इति पदं न दीयते तर्हि सवर्णसंज्ञा न स्यात्। भवतः कथनम् एतद् वर्तते तर्हि सूत्रारम्भ सामर्थ्यात् तत्र सवर्णसंज्ञा भवतोरिति कथं नोच्यते। तदा कथ्यते यत् रेफोष्मणां सवर्ण संज्ञा निवृत्त्यर्थम अत्र
एतत् सूत्रं चरितार्थं भवति, अतः सूत्रवैयर्थ्यापत्तिर्न जायते। अतएव अग्रे भाष्यकाराः कथयन्ति यत् रेफोष्मणां सवर्णाः न सन्ति। अयं विचारः सञ्जातः। वार्तिककारः एव तत्र समाधानमपि ददाति यत् तस्या वचनं वचनप्रामाण्यात्, अर्थात् तस्य इति वचनस्य सूत्रयोजनस्य आवश्यकता नास्ति। अन्यस्य तुल्यास्य प्रयत्नः अन्यसवर्णसंज्ञः कस्मान्न भवति इत्यपि तत्र प्रश्नः भवति चेत् तस्य इति पदस्य योजना न क्रियते तर्हि कथम् अन्यस्य तुल्यास्य प्रयत्नेन सवर्णसंज्ञायाः निषेधः स्यात्? उच्यते वचनप्रामाण्यात्। सवर्णसंज्ञा वचनसामर्थ्यात्। यतोहि सवर्ण इति शब्दः वर्तते, तो सवर्णसंज्ञा या क्रियते तत्र सवर्णसंज्ञा वचनं यत् तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रं वर्तते, तस्य सामर्थ्यात् अत्र अन्यस्य सवर्णसंज्ञा न भवितुमर्हति। यदि अन्यस्य तुल्यास्य प्रयत्नः अन्यसवर्णसंज्ञा स्यात्, सवर्णसंज्ञा वचनम् अनर्थकं स्यात्। यतोहि सूत्रस्य मुख्यं कार्यं रेफोष्मणां सवर्णसंज्ञायाः निवृत्तिर्नास्ति। मुख्यं प्रयोजनं वर्तते सवर्णसंज्ञा विधानं। चेत् तद्भवति तर्हि सूत्रस्य सार्थकता जायते, न भवति चेत् सूत्रस्य वैयर्थ्यापत्तिः जायते। यतोहि तत्र यत् कार्यं येन सूत्रेण क्रियते तत् कार्यविधानमेव तत्र समुचितं भवति। एतत् सवर्णसंज्ञा सूत्रम्, सवर्णसंज्ञा विधानं तस्य प्रयोजनं वर्तते। चेत् तदपि न विदधाति तर्हि सूत्रस्य वैयर्थतापत्तिः आगच्छत्येव इति कृत्वा वचनसामर्थ्यात् तत्र अन्यस्य तुल्यास्य प्रयत्नः अन्यसवर्णसंज्ञा न भवति एवं रूपेण समाधानं ददाति। अत्र कश्चन विचारः भवति। विचारः कः? विचारः भवति तत्र विकल्प प्रदर्शनस्य सत्त्वात्। विकल्प प्रदर्शनं वर्तते सम्बन्धि शब्दैर्वा तुल्यम्। यदा सवर्णसंज्ञावचनम् अनर्थकं स्यात् तत्सामर्थ्यात् तत्र सवर्णसंज्ञा अन्यस्य न भविष्यति इति चेत् अनेनैव समाधेन सर्वं सिद्ध्यति। तर्हि कथं पुनः सम्बन्ध शब्दैर्वा तुल्यम् इति कथनस्य आवश्यकता वर्तते? अयमपि कश्चन विचारः भवितुमर्हति। तदा उच्यते यत् शास्त्रद्वारा तत्र सामर्थ्य परिकल्पनं विनैव किम् एतत् समाधानं भवितुमर्हति न वा इति तावद् विचारः। सामर्थ्य कल्पनम् अपि दोषकरं भवति कदाचित्। अतएव सम्बन्धि शब्दैर्वा तुल्यम् इति वार्तिकेन अन्यत् समाधानं कृतवान् भगवान् तत्र कात्यायनः, तथैव व्याख्यातवान् महर्षिः पतञ्जलि। सम्बन्ध शब्दैर्वा पुनस्तुल्यमेतत्। यतोहि यः सम्बन्धि शब्दः भवति सः स्वकीयं सम्बन्धिनमेव गृह्णाति, न तु अन्यत् गृह्णाति। तद्यथा सम्बन्धि शब्दाः वर्तन्ते मातरि वर्तितव्यं पितरि शुश्रूषितव्यम् इति वाक्यं वर्तते। अत्र स्वमातरि वर्तितव्यं स्वपितरि शुश्रूषितव्यम् एतत् कथनं नास्ति। मातृ शब्दः वर्तते तो यन्निरूपित मातृत्वं
वर्तते तस्यैव तन्निरूपित मातृत्वस्यैव ग्रहणं स्यात्। अत्र यस्य व्यक्ति विशेषस्य या जननी माता भवति तस्यैव तत्र कर्तृत्वेन ग्रहणं भवति। वर्तनकर्तृत्वं शुश्रूषणकर्तृत्वं वा शुश्रूषाकर्तृत्वं वा तत्रैव गम्यते। यतोहि सम्बन्धिशब्दः वर्तते तत्र निरूपकत्वेन तस्य गृह्णीयते। तत्र यत् मातृनिरूपकत्वं यत्र वर्तते पितृनिरूपकत्वं यत्र वर्तते कस्मिन् पुत्रविशेषे तन्निरूपित मातृत्वं मातरि भवति पितरि च भवति। तस्मात् हेतु इति सम्बन्धिशब्दः वर्तते। अत्र इत्थं न भवति स्वस्यां मातरि वर्तितव्यं स्वस्मिन् पितरे वर्तितव्यं वा एवं तत्र कथनं न भवति। केवलं मातरि वर्तितव्यं पितरि शुश्रूषितव्यम् इति कथनेनैव स्वस्यां मातरि वर्तितव्यं स्वस्मिन् पितरि शुश्रूषितव्यम् एतस्य ज्ञानं स्वतः एव जायते सम्बन्धिशब्दत्वात्। अत्र यतोहि सम्बन्धात् चैतद् गम्यते या यस्य माता यश्च यस्य पिता भवति एवं इहापि तथैव स्यात्। अत्र आस्यं नाम ताल्वादिस्थानं प्रयत्नः नाम आभ्यन्तर प्रयत्नः। यस्य वर्णस्य आस्य प्रयत्नौ तुल्यौ भवतः तस्यैव सवर्णसंज्ञा भवति। तुल्यस्य प्रयत्नं सवर्ण इति सूत्रस्य तात्पर्यं वर्तते। अत्र आस्य शब्दः प्रयत्नशब्दः सम्बन्धिशब्दः वर्तते। ययोः एतयोः तुल्यता यस्य वर्णस्य भवति तादृशः यः कश्चन अन्यः वर्णः तुल्यास्य प्रयत्नः तयोरेव अत्र सवर्णसंज्ञा भवति तेन ज्ञायते। तो संबंध शब्दौ एतौ तत्र संबंधात् एतत् गन्तव्यं यत् प्रति यत् तुल्यास्य प्रयत्न तत्प्रति तत् सवर्णसंज्ञं भवति इति सम्यक्तया व्याख्यातवान् भाष्यकारः। अर्थात् यं वर्णं प्रति यत् तुल्यास्य प्रयत्नं भवति तत्प्रति तत् सवर्णसंज्ञं भवति इति एवं रूपेण सम्बन्धशब्देन ज्ञायते। अतः अत्र कश्चन दोषः न भवति अनेनैव तत्र सर्वं समाहितं जायते। एवं रूपेण अत्र तादृशः विचारः वर्तते। अत्र अतएव तत्र तथा विचार यदा तत्र तुल्याय कन्या दातव्य तत्र इत्युक्ते तत्र भिन्न जात्युत्पन्नाय तुल्याय ब्राह्मणः कन्यां न ददाति, या क्षत्रियः न ददाति, या वैश्यः न ददाति, या शूद्रः न ददाति, अपितु यः ब्राह्मणः तत्तुल्यः तत्र वरः कश्चन ब्राह्मणः एव भवेत्। क्षत्रियायाः कन्यायाः कृते क्षत्रियः भवति, वैश्यायाः कन्यायाः कृते वैश्यः भवति, शूद्रायाः कन्यायाः कृते शूद्रः भवति। समानजातिष्वेव वैवाहिकं कार्यं विधीयते इति शास्त्रकथनं वर्तते। परम्परायाः सम्पादकत्वात् अतएव कैयटः तथा व्याख्याति। तत्र तुल्याय कन्या दातव्य इत्युक्ते न शूद्रेण तुल्याय कन्या ब्राह्मणः कन्यां ददाति अपितु आत्मना तुल्याय। यथा सः यादृशः आचारसम्पन्नः विद्वान् वर्तते तथैव तत्सदृशः कश्चन ब्राह्मणः विद्वान् वर्तते। परम्परानुसारं यस्य क्रिया वर्तते तस्मै तुल्याय ब्राह्मणाय तत्र ब्राह्मणः कन्यां ददाति एवं रूपेण तत्र विचारः भवति। एवमेव यस्य वर्णस्य यादृशं तत्र ताल्वादिस्थानं भवति यादृशश्च तत्र आभ्यन्तरः प्रयत्नः भवति तत्तुल्ये यः कश्चन समानास्य प्रयत्नः वर्तते तयोः
परस्परं सवर्णसंज्ञा जायते एवं रूपेण तत्र विचारः प्रदर्शितः। इत्थं तुल्यास्य प्रयत्नं सवर्णमिति सूत्रविषये तत्र विचारः सञ्जातः। अधुना तत्र उच्यते यत्र अ इत्यस्य सवर्णाः अकाराः सन्ति, इत्यस्य इकाराः सन्ति, इत्यस्य उकाराः सन्ति, किन्तु तत्र रि लृ इत्यपि विषये तत्र चर्चा करणीया। यतो हि प्रयोगाः भवन्ति तवल्कारः इति प्रयोगः वर्तते, एवं तत्र होत्रीकारः इति रूपं वर्तते। होत्रीकारः तत्र द्विधा भवति। होत्रिधन ऋकारः तत्र दीर्घे सति होत्रीकारः एवं होत्रिधन नृकारः उभयोः मध्ये तत्र दीर्घः ऋकारः भवति, न होत्रीकारः इति रूपं तस्यापि सिद्ध्यति। अत्र होत्रीकारः इति रूपं होत्रिधन नृकारः इति विग्रहे सति कथं स्यात्, सः प्रयोगः कथं सिद्धः स्यात् इति विषये विचारः करणीयः भवति। अतएव वार्तिककारः कथयति ऋकार ऋकारयोः सवर्ण विधिः, अर्थात् सूत्रेण तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रेण ऋकार ऋकारयोः परस्पर सवर्ण संज्ञा न भवितुमर्हति। कथं? स्थान भिन्नत्वात्। ऋकारस्य मूर्धास्थानं ऋकारस्य दन्तस्थानं भिन्नस्थानत्वात् अत्र तुल्यास्य प्रयत्नत्वं न वर्तते उभयोः, तस्मात् हेतोः सवर्ण संज्ञा न भवितुमर्हति इति कृत्वा अपूर्वं वचनम् अत्र करणीयम् उभयोः सवर्ण संज्ञार्थम् इति एतस्य विचारस्य आशयः वर्तते। अतएव तत्र ऋकारयोः सवर्ण विधिः एतद्वार्तिकमपि तत्र स्थापितं वर्तते। सर्वेषु व्याकरणग्रन्थेषु ऋल्ऋवर्णयोः विधा सावर्ण्यं वाच्यम्, ऋल्ऋवर्णयोः विधा सावर्ण्यं वाच्यम् इत्येवं रूपं वार्तिकं वार्तिकारस्य कुत्रापि नास्ति। वार्तिकं तु ऋकार ऋकारयोः सवर्णभिः इत्येवमेव वर्तते, किन्तु तादृशं रूपं तत्र दत्तं वर्तते व्यवस्थितं ऋल्ऋवर्णयोर्विधा सावर्ण्यं वाच्यम् इति रूपेण, यत्र समेषां तत्र सम्यक्तया ज्ञानं स्यात् इति। एवमेव अत्र विचारः वर्तते। अत्र भाष्यकारः व्याख्यात्यपि ऋकार ऋकारयोः सवर्ण संज्ञा विधेया होत्रिलृकारः होत्रीकारः यथा प्रयोगः अस्माभिः पूर्वं प्रदर्शितः, स एव प्रयोगः अत्र भाष्येऽपि वर्तते। होत्रिधन नृकारः होत्रीकारः इति रूपं, होत्रीकारः इति रूपं यद् वर्तते होत्रिधन नृकारः इति विग्रहे सति तस्य सिद्धिः कदापि न भवितुमर्हति केवलं तुल्यास्य प्रयत्नं सवर्णिति सूत्रमाध्यमेन। तस्मात् हेतोः एतद्वार्तिकमपि अपूर्वविधित्वेन स्वीकरणीयमित्यर्थः। अपूर्वविधित्वं नाम तत्र अपूर्वविधि इत्युक्ते तत्र विधिसूत्रेण नहीं, संज्ञासूत्रत्वेन। संज्ञाविधानमपि तत्र तथा भवति इति कृत्वा तत्र विधिशब्दस्य यद्य प्रयोगः तादृशः वर्तते, किन्तु संज्ञाविधानं तत्र विधिसूत्रत्वेन तस्य उल्लेखः न जायते, अपितु शक्तिबोधकत्वेन संज्ञासूत्रत्वं तेषु वर्तते। अत एव तस्मिन् वार्तिकेऽपि तत्र संज्ञा तत्र विधायकम् एतद्वाक्यं भवति। अत्र प्रयोजनं किं प्रयोजनम्? आकाशसवर्णे दीर्घ इति दीर्घत्वं यथा स्यात्। होत्रिधन ऋकारः इत्यत्र सवर्णसंज्ञा ऋकारयोः ऋकारो भवति चेत् तदा अकः सवर्णः अच् भवति ऋकारः, तस्मिन् परे पूर्वपरयोः स्थाने अत्र दीर्घरूपः एकादेशः भवति, तेन होत्रीकारः इति सिद्ध्यति। भाष्यकारः कथयति नैतदस्ति प्रयोजनम्, एतत् प्रयोजनमस्त्येव न। वक्षत्येतत् सवर्ण दीर्घत्वे ऋतिरिवा वचनं लृतिलृवा वचनं। तत्र सवर्ण विषये वर्तते ऋति सवर्णे रिवा लृति सवर्णे लृवा
इति वार्तिकद्वयं तत्र अग्रे सूचनीयं वर्तते। तेनैव अत्र दीर्घः स्यात्। अत्र अनयोः सवर्णसंज्ञा विधानं यद् भवता उच्यते तदर्थं तत्र अपरम् एकं तत्र अपूर्वं वाक्यम् उच्यते रीवर्णयोः सवर्ण विधिः एव रूपेण तस्य अपूर्ववाक्यस्य परिकल्पनस्य आवश्यकता नास्ति। अनेनैव यतोहि एतद् वार्तिकद्वयम् अग्रे तत्र कथनीयं वर्तते। अतएव भाष्यकारः कथयति वक्षति एतत्, अर्थात अग्रे एतस्य वार्तिकस्य आवश्यकता भवति। ऋतिसवर्णे रिवा लृतिसवर्णे लृवा इति वार्तिकं तत्र कथनीयं वर्तते। अतएव तत्र ऋतिरिवा लृतिलृवा ऋतिरिवा वचनं लृतिलिवा वचनम् एवं रूपेण तत्र कथनीयं वर्तते। तेन ऋकारे प्रत्यये दीर्घः ऋकारः विकल्पेन भवति। लृकारे परे तत्र विकल्पेन लृकारः भवति। एतस्य कथनस्य कः आशयः? अत्र यतोहि लृकारः दीर्घः न भवति, ह्रस्वः भवति अथ च प्लुतः भवति। प्लुत विधानं तत्र गुरोरहितोऽनन्तापेकैकस्य प्राचाम् इति सूत्रेण तत्र जायते निरुक्तशिख इत्यादिषु स्थलेषु। तदर्थं तत्र प्लुतः भवति। प्रश्नः भवति प्लुतः कथं न भवति? प्लुतत्वं नाम द्विमात्रिकोच्चारणत्वं। तो द्विमात्रिकोच्चारणं यथा ऋकारस्य भवति रि इत्युच्यते, तर्हि लृ इत्यपि तत्र द्विमात्रिकम् उच्चारणं कर्तुं शक्यते लृकारस्यापि लृ इत्येव रूपेण। तदा उच्यते केवलम् उच्चारणमात्रेणैव कस्यचित् वर्णस्य सत्ता न भवति। कदा भवति सत्ता? सत्ता भवति तस्य प्रयोगे सत्वेन। दीर्घस्य लृकारस्य कस्मिन्नपि प्रयोगे सत्ता नास्ति। तो प्रयोगे सत्ता भावात् दीर्घः लृकारः नास्ति इत्युच्यते। अतएव सिद्धान्तकौमुद्यां लघुसिद्धान्तकौमुद्याम् इत्यादिषु ग्रन्थेषु तत्र ऋकारस्य 12 तस्य दीर्घाभावात् एव रूपेण तत्र कथितं वर्तते। भाष्यकारः अत्र तत्र कथयति तत्सवर्णे यथा स्यात् इह मा भूत् दध्लृकारः मध्लृकारः तत्सवर्णे, अर्थात ऋकारात् सवर्णे ऋकारे परे ऋकारात् सवर्णे लृकारे परे तत्र दीर्घः ऋकारः स्यात्। एवं तत्र विचार अन्यत्र न स्यात्। यथा दधि ऋकारः वर्तते, दधि लृकारः वर्तते, मधु लृकारः वर्तते। तो दधि लृकारः मधु लृकारः यण् भवति इति सूत्रेण। सवर्ण ग्रहणं न क्रियते, अर्थात ऋकार लृकारो सवर्ण विधि नोच्यते, तर्हि अत्रापि दीर्घस्य प्रसंगः स्यात् यण् न स्यात् इति कृत्वा अत्र सवर्ण कथनम् उभयोः आवश्यकं वर्तते। तत्रोच्यते यदेतत् सवर्ण दीर्घत्वे ऋति इति एतत् ऋतः इति वक्ष्यामि। अर्थात ऋकारात् ऋकारे परे दीर्घः ऋकारात् ऋकारे परे दीर्घः तत्र भवति। अतः भाष्यकारः कथयति यदेतत् सवर्ण दीर्घत्वे ऋति इति एतत् ऋतः इति वक्ष्यामि। अर्थात ऋतः ऋति परे दीर्घः ऋतः लृति परे दीर्घः ततः लृति इति कथ्यते। लृकारे लृ भवति ऋत इत्येव, अर्थात ऋकारात् लृकारे परे तत्र लृ भवति। लृ भवति इत्यस्य किं तात्पर्यम्? यतोहि अत्र स्वरूपं किमस्ति? स्वरूपं वर्तते तत्र ऋकारात् ऋकारे परे तत्र संहितायां
होत्र ऋकारः होत्रीकारः इति रूपद्वयम् कथं तद् इति तत्र प्रकृतिभावः भवति। प्रकृतिभाव यदा प्रकृतिभावः तदा होत्री ऋकारः इति रूपम् यदा प्रकृति न भावः न भवति तो तत्र वैकल्पिकविधिः अयं भवति। अस्मात् हेतोः अत्र तत्र संहिताया तत्र अभावे तत्र होत्रीकारः इति रूपं जायते। तद् रूपद्वयं भवति होत्री ऋकारः होत्रीकारः इति रूपद्वयम्। एवं ऋकारेऽपि तथैव भवति। ऋकारे यदा तत्र ऋत्यकः इति ह्रस्वमुच्यते प्रतिभावः भवति तदा होत्री ऋकारः इति रूपम्। अभावपक्षे तत्र होत्रीकारः इति भवति। कदाचित् होत्लृकारः इति तत्र रूपं भवति। होत्रीकारः होत्लृकारः इति रूपत्वम्। होत्लृकारः इति कथं स्यात्? यतो लृकारः दीर्घ अस्त्येव नहि, किन्तु तत्र लिति ल्रीवा वचनम् इति माध्यमेन तथा रूपद्वयं भवितुमर्हति। एतद् भाष्यकारस्य आशयः वर्तते। अत्र पुनः भाष्यकारः कथयति तन्न वक्तव्यं भवति। अर्थात् तत्र द्वौ अपि दीर्घौ रि लृ इति तत्र ऋकारे तत् कदाचित् रि इति दीर्घः भवति, कदाचित् तत्र ह्रस्वः भवति, किन्तु ऋकारे परे तत्र रि इति भवति लृ इति भवति सवर्णसंज्ञायां सत्यम्। अतः एतस्य आवश्यकता नास्ति। उच्यते अवश्यं तद्वक्तव्यम्। अत्र एतस्य ऋकारस्यापि कथनस्य आवश्यकता वर्तते। कथम्? ऊकालोज्झ्रस्व दीर्घप्लुतः इति सूत्रेण तत्र ऋकारस्य तत्र ह्रस्वसंज्ञा भवति, ऋकारस्य ह्रस्वसंज्ञा दीर्घसंज्ञा प्लुतसंज्ञा भवति। एवमेव ऋकारस्यापि तत्र ह्रस्वसंज्ञा भवति प्लुतसंज्ञा भवति। तो कथम् एतस्य विधानं स्यात्? तदा उच्यते न च ऋकारः लृकारो वा अजस्ति कथं स्यात्? यतोहि तत्र सिद्धान्तकौमुद्यां प्रतिपाद्यं ऋति सवर्णे रि वा लृति सवर्णे लृ वा इत्यत्र तत्र अच् रूपः यः ऋकारः लृकारः तस्मात् भिन्नः वर्तते ऋति सवर्णे रि वा इत्यत्र ऋकारः लृ सवर्णे लृ वा इत्यत्र लृकारः। तत्र मध्ये तत्र एवं अर्थः भवति। तत्र अज्भागस्य अज्भागः वर्तते, अज्भागस्य मध्ये तत्र र इति भवति। एवं तत्र अज्भागस्य मध्ये ल इति भवति। तदा एवं रूपेण तादृशं वचनं वर्तते। तत्र सम्यक्तया तत् प्रतिपादितमस्ति। तत्र स्वरूपम् इत्थं वर्तते। तत्र दीर्घविषये तत्र अकासवर्णे दीर्घः इति विषये तत्र अयं विचारः समागतः। तत्र तथा व्याख्यातमस्ति। तत्र ऋति सवर्णे रीवा लृति सवर्णे लृवा इत्येवं रूपेण तत्र व्याख्यातं वर्तते। तत्र एतादृशं स्वरूपं तत्र दत्तम्। अतएव अत्र इत्थमुच्यते यत् अनयोः मध्ये तस्य स्वरूपम्। फलतः अत्र अच्त्वं पूर्णरूपेण नास्ति। कथं तर्हि तस्य ह्रस्वसंज्ञा दीर्घसंज्ञा प्लुतसंज्ञा भवति?